श्री हरये नमः श्री हरये नमः गोपिका जीवन स्मरणम् अथ विंशोऽध्याय शौनक उवाच महीं प्रदेष्टा मध्यस्थ सौते स्वायंभवो मनः कान्वतिष्ठते द्वाराणि मार्काया वरजन्मना क्षत्ता महाभागवतः कृष्णस्यैकान्तिकः सुहृद् यस्तत्याजाकृतं कृष्णे सापत्यम् अगवानिति द्वैपायनादनवरो महित्वे तस्य देगजः सर्वात्मनाशितः कृष्णं तत्पदाश्चाप्यनुमृतः किमन्वपृच्छन् मैत्रेयं विरजाकातीर्थसेवया उपगम्ये कुशावर्तकासीनं दत्तवित्तमुः तयोः संवदतो सूते प्रवृत्ता ह्यमला कथाः आपो गङ्गा इवागग्निः हरिः पादाम्बुजाश्रयः तानकीर्तय भद्रं ते कीर्तन्योदारकर्मणः रसज्ञः कोणुदृप्येते हरिलीलामृतं पिबन्ने एवम् उग्रश्रवा पृष्टः ऋषिभिः नैमिषायनैः भगवत्यर्पिताध्यात्मस्थानाः श्रूयतामिति सूत उवाच हरेः दधक्रोडतनो समागया निशम्ये गोरुद्धरणं रसातलात् लीलां हिरण्याक्षमवद्यजा हतौं सञ्जातहर्षो मुनिमाघ भारतः विदुरवाचेगे प्रजापतिपति सृष्ट्वा प्रजासर्गे प्रजापतीने किमारभतमे किमारभतमे ब्रह्मन्ने प्रब्रूह्यव्यक्तमार्गविध ये मरीच्यादयो विप्रः यस्तु स्वायम्भुवो मनुः ते वै ब्रह्मणगादेशात् कथमेचिदभावयन्ने सद्वितीया किमसृजत् स्वतन्त्रा उदकर्मसु आजो आहुस्विति संवदा सर्वैदं स्मे समकल्पयन्ने मैत्रेय उवाच दैवेन दुर्वितर्केण परेणानि विषेण च जातक्षोभात् भगवतो महानासीत् गुणत्रयात् रजप्रधानान् मगताः त्रिलिङ्ग्यो दैवचोदितात् दातसर्जभूतादिः विगतादीनि पञ्चजः तानि चैकेकजस्रष्टुम् असमर्थानि भौतिकम् सम्मत्वे दैवयोगेन हैवमण्डम् अवासृजम् शोषयिष्टाब्धिसलिले आण्डकोशो निदात्मकः साग्रं वै वर्षसाहस्रं मन्दवासी तमीश्वरः तस्य नाभेरभूत्पब्दं सहस्रार्कोरुदीधिति सर्वजीवनिकायुगो यत्र स्वायम्भुवस्वराट् स्वयमभूत्स्वराट् सोऽनिविष्टो भगवता यस्येते सलिलाशये लोकसंस्थां यथा पूर्वं निर्ममे संस्थया स्वजा ससर्जच्छागजा विद्यां तच्च पर्वाणमग्रतः गा तामिश्रमं धतामिश्रं तमो मोहो महातमा महातमः विषसज्जात्मनः कायं नाभिनन्दन् तमोमयमूगुं जगृहुः यक्षरक्षांसि रात्रिं क्षुद्रन् समुद्भवाम् क्षुद्रुभ्याम् उपसृष्टास्ते तं जग्ध्वम् अभिद्रवुः मा रक्षतीनं जक्षध्वम् इत्युजुः क्षुद्रुरद्विताः देवस्थानाः संविघ्नो मां जक्षत रक्षते अहो मे यक्षरक्षांसि प्रजायूजं दभूवीथे गे देवतः प्रभजगायाया दीव्यन्ने प्रमुखदोभजम् असृजत् ते अकाशुर्देवयन्तो विशिष्टां तां प्रभामकः देवो देवाञ्जघनतः भजति स्माति लोलुपादेगे तजेनं लोलुपतया मैथुनायाभिपेधिरे ततो गसंस भगवान् आसुरैः निरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतः परापतत् स उपव्रज्य वरदं प्रपन्नार्तिहरं हरिम् अनुगृहाय भक्तानाम् अनुरूपात्मदर्शनम् पाहि मां परमाप्तं से प्रेषणेनाभृतं प्रदाः ताजिमाजभिजुं तापा उपाक्रामन्ति मां प्रभो तमेकः किल्लोकानां क्लिष्टानां क्लेशनाशनः तमेकः क्लेशदस्तेषामनासन्नपदां तव सोऽवधार्याथ कार्पण्यं विविक्ते विविक्ताध्यात्मदर्शनः विमुञ्चात्मतनं घोरामित्युक्तो विमोचके गे ताहां कणच्चरणाम्भोजां मदविह्वलोचनां काञ्चीकलापविलसद्दुकूलच्छन्नरोदसम् अन्योन्यश्लेषयोत्तुङ्गनिरन्तरपयोधरां सुनासां सुद्विजां स्निग्धहासलीलावलोकनां गूहन्तीं व्रीडयात्मानं नीलालकवरूथिनीम् अवलम्भ्यासुरः उपलभ्यासुरा धर्म सर्वेगे सममुघो स्त्रियम् अघोरूपमघो धैर्यं नघो अस्यानवं वजः मध्ये कामकजा कामयमानानाम् अकामेव विसर्पतीं विदर्कयं दीभगुदा तां सन्ध्यां प्रमदाकृतिम् अभिसंधाव्य विश्रम्भात् पर्यपृच्छत् कुमेधसखा काशीः क्वा कस्यासि रम्भोरु कोवी कोवार्थस्तेऽत्र भामिनीं रूपद्रविणपण्येन दुर्भगां नो
विवादसेगे या वा काचित्त्वमबले दृष्ट्या सन्दर्शनं तमे उत्सनोषीक्षमाणानां कन्दुकक्रीडया मनः नैकत्र ते जगति शालिनि पादपद्मं घ्नन्त्या मुगुः करतलेन पतत्पतङ्गं मृद्धं मृद्यं विषीदति मृगस्तनभारभीतं शान्तेव दृष्टिरमलान् सुशिकासमूगः इति सायन्तनीं सन्ध्यामसुरः प्रवदाजतीं प्रलोभयन्तीं जगुः मत्वा मूढभयः श्रियं रहस्य भावगम्भीरं विघ्नं चात्मानमात्मना कान्त्यावसर्ज भगवान् गन्धर्वाप्सरसां गणानि विससर्ज तनुं त्वां वि ज्योत्स्नां कान्तिमजीं प्रजां तगैव चाजुतु प्रीत्या विश्वावसपुरोगमाः सृष्ट्वा भूत विशाचां च भगवान् आप्तन्त्रिणागा दिग्वाचसो मुक्तगेशान् वीक्षितामीलयदृशौ जगृगुः तद्विशिष्टां तां दृम्भणाख्यां तनुं प्रभो निद्रामिन्द्रियविक्लेदः गजा भूतेषु दृश्यते एके येनोच्छिष्टां दृष्टयन्ति तमुन्मातं प्रचक्षति ऊर्जस्वन्तं मन्यमानः आत्मानं भगवानजः साध्यान् गणान् पितृगणान् परोक्षेण अभिज प्रभुः स त आत्मसर्गं तं काजं पितरः प्रतिपेदिरे साध्येभ्यश्च पितृभ्यश्च कवयो यद्भितं तवे सिद्धान् विद्याधरां चैव तिरोधानेन सोऽव्रजत् तेभ्यो यदात्तमात्मानम् अन्तर्धानाख्यमद्भुतं स किन्नरान् किम्पुरुषान् प्रत्यात्म्येनाभजत् प्रभुः महानयन् आत्मनात्मानम् आत्माभासं विलोकयन् ते तु तज्जगृहोरूपं व्यक्तं यत्परमेष्ठिना मिथुनीभूय गायन्तः तमेवोषसि कन्दुभिः देहेन वि भोगवता सजानो बहुचिन्तया गा सर्गेऽनुभजति क्रोधात् उत्सर्जः तब्दभुः ये हीयं तामुदः केशः अघयस्तेऽङ्गजज्ञिरेगे सर्पः प्रसर्पद क्रूरः नागा भोगोरगन्थनः स आत्मानं मन्यमानः कृतकृत्यं निवाप्तभुः तदा मनोन्वसर्जां ते मनसः लोकभावनान् तेभ्यःसो व्रजत् स्वीयं पुरं पुरुषम् आत्मवान् तां दृष्ट्वा मे पुरा सृष्टाः प्रवसन्तुः प्रजापतिम् अहो एतज्जगत्स्रष्टः सुकृतं वसति कृतं प्रतिष्ठिता क्रिया यस्मिन् साकमन्नमदामहे गे तपसा विद्यया युक्तो योगेन सुसमाधिना ऋषीन् ऋषिकेशः ससर्जाभिमता प्रजाः तेभ्यश्चैकैकजः स्वस्य देहस्यां समतावजः यत्तत् समाधिवि समाधि योगर्धि तपो विद्या विरक्तिमत् श्रीहर श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा